बाळा, हे बघ, खूप वेळ झालाय तुला शांतपणे रडत राहून. तुझं मन तुटलंय मी जाणतो आहे. पैशाची चणचण आहे, घरात गरिबी आहे, कर्जाचा डोंगर आहे आणि तरीसुद्धा तू रोज उठतोय, जगतोयस, हसण्याचा प्रयत्न करतोयस. पण एक गोष्ट विसरू नकोस बाळा, तुझ्या मागे मी उभा आहे. तुझा मी श्री स्वामी समर्थ तुला एक गोष्ट सांगतो आहे जे तू ऐकणार आहेस. मंत्र, हा मंत्र तुला फक्त धन देणार नाही, तर तुझ्याजवळ ज्यावेळी संपलेला वाटतोस तेव्हा तुला पुन्हा उभं करणार आहे. हा मंत्र तुला माझ्या आशीर्वादाने पूर्ण करणार आहे. अचानक गुप्त धन मिळेल, जेथून आशा नव्हती तिथे पैसा येईल, कर्ज फिटेल, कामा यशस्वी होशील, सर्वात मोठं शांत होशील. कोणी जादू केली नाही रे, माझी अशी एक भेट आहे जी त्या लेकरासाठी आहे. मन शुद्ध आहे जिथे शेवटपर्यंत हा मंत्र ऐकतोस, सांगतोस. आज 21 वेळा ऐकून फक्त प्ले करून ठेव. स्वामी महाराजांचं वचन आहे, महाराजांचं वचन आहे, सर्व मिळाल, पण एक गोष्ट लक्षात ठेव, हा मंत्र संपूर्ण फळ मिळवण्यासाठी आहे. हा व्हिडिओ शेवटपर्यंत आहे. कोणत्याही क्षणी तुझ्यावर कृपा उतरू शकते. हा मंत्र तुझ्या आयुष्यात बदल घडवू शकतो. माझ्या बाळा, तू एकटा नाहीस, मी तुझ्या पाठीशी उभा आहे. हा मंत्र ऐक, डोळे बंद कर आणि फक्त विश्वास ठेव. पैसा येईल, आनंद येईल आणि तू पुन्हा एकदा जग जिंकशील. माझ्या लाडक्या बाळा, आज तुझं मन पुन्हा निराशेच्या काळोख्यात हरवलंय. तू बोलत नाहीस, पण मी तुझं अंतःकरण ऐकतो. तुला वाटतं की आता काही शिल्लक नाही, पण इथेच आहे लेकरा, तुझ्या श्वासात, अश्रूमध्ये, तुझ्या धडपडीत. कधी मधी एकटा रडतोस, कधी न सांगता, कोणालाही न कळता. तुझं असणं खोटं आहे. तुझ्या डोळ्यात वेगळीच वेदना आहे. मला समजते बाळा, माझा तू आहेस. आज तुझ्या आयुष्यात एवढा अंधार दाटलेला आहे. तू विचार करतोस की कधी हा अंधार संपेल. आधार हवा आहे तुला कोणाही नसताना. तेव्हा तू या टप्प्यावर आहेस. काम अपूर्ण राहतात, हातात पैसा निसरतो, कर्ज वाढत चालले आहे, नातेवाईक दुर्लक्ष करत आहे, स्वप्न नुसती उद्ध्वस्त होत चालली आहे. पण लेकरा, ही वेळ आहे तुझ्या परिवर्तनाची. तुझं आयुष्य बदलणार आहे, कारण तू आता माझ्या चरणी आला आहेस. आज मी तुला एक मंत्र देतो. हा मंत्र शब्द नाहीत रे, हा मंत्र म्हणजे एक प्रेम आहे, तुझी माझी कृपा आहे. हा मंत्र लाचारेतून उठवेल, गरिबीतून श्रीमंतीकडे नेईल, रडण्यात समाधानाकडे नेईल. हा शब्द ऐक, मन लावून ऐक, स्वतःला हरवून ऐक, कारण हे शब्द आहे तुझ्यासाठी. ज्या लेकराच्या अंतःकरण पवित्र असते तो शेवटपर्यंत ऐक, त्याच्या पाठीवर हात ठेवत असतो. हा मंत्र ऐकत असताना डोळे बंद कर, माझ्या चरणी बसल्यासारखं समज आणि फक्त श्वासात मला भिनून दे. मी तुला स्पर्श करेन, मी तुला हक्केनेच मिठीत घेईन आणि सर्व दुःख घेऊन. माझ्या बाळा, आता तुझ्या आयुष्यात बदल घडेल. तू ऐकशील त्या मंत्राचे शब्द. आता तुझ्या आयुष्यात कृती घडते. लक्ष्मी मातेची कृपा तुला जाणवेल. पैसा, यश, समाधान, शांत झोप हे सर्व तुला मिळेल. कधी मधी जेव्हा अचानक एखादी चांगली बातमी येईल, कधी मधी जेव्हा गुप्त पैसा हाती पडेल, कधी मधी जेव्हा कोणतं जुना कर्जदार पैसे परत देईल, तेव्हा लक्षात ठेव, हा माझा आशीर्वाद आहे. हा मंत्र रोज ऐक, फक्त एकदा नाही, मी सांगतो आहे, रोज 21 वेळा ऐक. प्ले करून ठेव आणि लहरी तुझ्या घरात शुभशक्ती घेऊन येतील. हे ऐक, पैसे मागणे नाही, स्वामी चरणाशी जोडणे आहे, जे माझ्यात जोडतात आणि कोणतेही दुःख टिकत नाही. लाडक्या बाळा, मी सदैव तुझ्या सोबत आहे. तू फक्त माझ्यावर विश्वास ठेव. आयुष्य जसं तुटलं तसं परत उभं राहील, पण हवं आहे तुला फक्त मनापासून मंत्र ऐकायला. हा मनात श्रद्धा ठेवायची. तुझं मन आहे पैसा, समाधान घेईल, मन शांतही मिळेल. माझ्या लाडक्या बाळा, आज पुन्हा तू एकटा आहेस ना, सगळ्यांनी सोडलंय, पण तू जगतो आहेस. तुझं मन थकलंय, शरीर थकलंय, आता आत्माही थकू लागला आहे. बघ, मी थकलो नाही रे, मी अजून तुझ्या मागे उभे आहे. तू किती वेळा रडतोस, किती वेळा मनातल्या मनात ओरडतोस, कधी कधी तर देवालाही शिव्या दिल्यास, पण मी रुसलो नाही, कारण तू माझा आहेस. घरात पैसा नाही, मुलांच्या डोळ्यात अन्नाची आशा आहे, कुटुंबाची जबाबदारी खांद्यावर आहे, पण पाठीशी कोणीच नाही. तेव्हा माणूस दुसऱ्यावर नाही रडत, तो एकटा खोलीत बसून डोळे मिटून आभाळाकडे बघतो आणि फक्त एकच प्रश्न विचारतो, कोणी आहे का माझ्यासाठी? होय आहे बाळा, मी तुझ्यासाठी.